गणनाथ सरस्वती रविशुक्र बृहस्पति पंचैतान् संस्मरे नित्यं वेदवाणी प्रवर्तयेत्। अद्य वयं ऋग्वेदस्य तृतीयमण्डलस्य तृतीयसूत्रस्य अध्ययनं कुर्मः। अस्मिन् सूत्रे एकादश ऋचाः सन्ति। अस्य सूक्तस्य द्रष्टारः विश्वामित्र ऋषिः तथा च छन्द जगतिः तथा अस्मिन् सूक्ते देवा सन्ति, वैश्वानरः तथा च अग्निः इति देवानाम् अस्मिन् सूक्ते वर्णनम् अस्ति। आदौ प्रथममन्त्रं पठामः। अस्य सूक्तस्य उपयोगं कदा भवति? वैश्वानराय इत्येकादशतृतीयसूक्तं वैश्वामित्रम्। अस्य अपरनाम वैश्वामित्रम् इति अस्ति। आष्ट्वालयन सूत्रे एकं सूत्रमस्ति, वैश्वानरीयं तु जागतं तु तथा च वैश्वानराय प्रथुपाजसे शम्नकवर्तते। अर्थात अस्य विनियोगं कदा भवति? अग्निष्टोमयागे अग्निमारुते शस्त्रे अस्य विनियोगं भवति। कस्य? अस्य सूक्तस्य। सूक्तस्य प्रथममन्त्रमस्ति हरिः ओम् वैश्वानराय प्रथुपाजसे विपो रत्नविधन्तधरुणे गातवे अग्निर्हि देवामृतो भुवस्यत्यथा धर्माणि सनतान दूषत। पुनः पठामः। वैश्वानराय प्रथुपाजसे विपो रत्नाविधन्तधरुणेषु गातवे अग्निर्हि देवामृतो दुवस्यत्यथा धर्माणि सनतान दूषत। अस्य पदपाठं पठामः। पदपाठमस्ति वैश्वानराय प्रथुपाजसे विपः रत्ना विधन्त धरुणेषु गातवे अग्निः हि देवान् अमृतः दुवस्यति अथ धर्माणि सनता न दुदूषत। अस्य भाष्यं पठामः। भाष्यमस्ति विपः इत्युक्ते मेधाविनः। मेधाविनः स्तोतारः प्रथुपाजसे। प्रथुपाजसे इत्यस्य को अर्थः? प्रथुपाजसे अस्य अर्थः बहुबलाय बहुअन्नाय च। विपः मेधाविनः स्तोतारः प्रथुपाजसे। प्रथुपाजसे अर्थात बहुबलाय बहुअन्नाय वा। अर्थात ये स्तोतारा सन्ति ते मेधाविनः तथा च बहुबलवान् तथा च बहुअन्नस्य एतत् तेन प्रदत्तं तेन ददातु। पाजः इत्यस्य को अर्थः? पाज शब्दस्य बलनामनः पठात्। अर्थात पाज शब्दस्य प्रयोगं
अन्न शब्दस्य कृते अत्र अस्ति। वैश्वानराय अग्नये धरुणेषु, धरुणेषु इत्यस्य को अर्थः, धरुणेषु इति धर्मेषु यागेषु रत्नां रमणीयानि स्तोत्राणि गातवे, अर्थात हे वैश्वानर नामक अग्नये अस्माकं यागेषु, अर्थात यागानां किं करोति तो रमणीयानि स्तोत्राणि गातवे, गातवे इत्यस्य को अर्थः, गातवे अर्थात सन्मार्ग लाभाय, स्तोताराणां सन्मार्ग लाभाय विधन्त परिचरन्ति कुर्वन्ति, का कुर्वन्ति, अग्निः स्तोताराणां सन्मार्ग लाभाय एतत् एतत् प्रदास्यन्ति। अमृतः इत्यस्य को अर्थः, अमृतः अर्थात मरणरहितः, अग्निः मरणरहितः, तथा च अग्निः देवान् दुवस्यति, दुवस्यति इत्यस्य को अर्थः, दुवस्यति अर्थात हविः प्रदास्यति, अर्थात देवानां कृते अग्निः हविं प्रदास्यति, अतः तेन दुवस्यति इति शब्दस्य प्रयोगम् अत्र भाष्यकारः कृतवान्। हविषां प्रदानेन परिचरति, दुवस्यति परिचरति अर्थात देवानां हवि प्रदानेन अग्निं प्रचरति। हि प्रसिद्धौ अध अतः कारणात् कोऽपि सनातनानि धर्माणि यज्ञान् न दुदूषत न दूषयति, तेन कारणेन कोऽपि जनाः सनातनधर्मे यज्ञान् न दोषयति, कथं न दोषयति, अग्निः तस्य रक्षणं करोति, तेन कारणेन कोऽपि यज्ञान् न दूषयति। अस्य हिंदी भाष्यं पठामः चेत् मेधावी स्तोता सन्मार्ग की प्राप्ति के लिए बहुत बलशाली अथवा बहुत अन्नवान वैश्वानर अग्नि के निमित्त यज्ञों में रमणीय स्तोत्रों का पाठ करते हैं। अग्नि कैसी है, तो मृत्यु रहित अग्नि हव्य द्रव्य प्रदान कर देवताओं की सेवा करते हैं। अतः तेन कारणेन कोपि अस्मिन् या सनातन धर्मे यागानां न दूषयति, इसीलिए कोई भी व्यक्ति सनातन यज्ञों को दूषित नहीं कर सकता है। द्वितीय मंत्रं पठामः। मंत्रमस्ति हरिः ओम् अंतर्धूतो रोदसी दस्म ईयते होता निखत्तो मनुषः पुरोहितः क्षयं बृहन्तं परिभूषति द्युभिर्देवेभिरग्निरिषितो धिया वशुः अंतर्दूतो रोदसी दस्म ईयते होता निषत्तो मनुषः पुरोहितः अयं बृहन्तं परिभूषति द्युभिर्देवेभिरग्निरिषितो धिया वशुः। अस्य पदपाठं पठामः। अन्तः दूतः रोदसी इति दस्मः ईयते होता निषत्तः मनुषः पुरहितः क्षयं बृहन्तं परिभूषति द्युभिः देवेभिः अग्निः ईशितः धिया वसुः। दस्म अस्य भाष्यं पठामः। दस्म इति दर्शनीय होता अग्निः दूतः, देवानां दूतः सा होता। कहा अग्नि, अग्नि कहा अग्नि देवानां दूत। रोदसी इत्युक्ते रोदस्योर्द्यावा पृथिव्योः अन्तः मध्ये ईयते गच्छति सा अग्निः, अर्थात द्यावा पृथिव्योर्मध्ये यः गच्छति सः अग्निः। मनुषः, मनुषः इत्यस्य को अर्थः मनोर्जातस्य मनुष्यस्य पुरोहितः। अग्निः कः तो देवानां पुरोहितः, तेन कारणेन अत्र मनुषा इत्यस्य प्रयोगं भाष्यकारं कृतवान्। मनोर्जातस्य मनुष्यस्य पुरोहितः सः अग्निः आहवनीयादिरूपेण पुरतः स्थापितः। कुत्र आहवनीयादिरूपेण अग्निः देवानाम् अग्रे स्थापितः। निषत्तः सन अग्निः द्युभिः, द्यु शब्दस्य को अर्थः द्यु इति
प्रकाशे अर्थात दीप्तिभिः कथम बृहन्तं महन्तं क्षयं यज्ञगृहं परिभूषति कः अग्निः यज्ञगृहं परिभूषयति अलङ्कुर्वति अतः तस्य द्युभिः इति नाम उक्तवान्। देवेभिः देवैः ईशितः प्रेषितः धियावसुः। धियावसु इत्युक्ते उत्कृष्ट बुद्धिमन्तः सा अग्निः प्रज्ञया प्रज्ञा इत्युक्ते बुद्धिमानसी। एतद्वे अग्निविशेषेण अर्थात् अस्मिन् मन्त्रे धियावसुः तथा च ईशितः एते द्वे अग्निः विशेषणः अस्ति। अस्य हिंदी भाष्यं पठामश्चेत् दर्शनीय होता अग्नि एवं देवताओं के जो दूत हैं तो वो क्या है, तो द्यावा और पृथ्वी के बीच में आते हैं, और मनुष्य जो है वो क्या है, तो अग्नि को देवताओं के सामने स्थापित करके उस देवताओं के गृह को अलंकित करते हैं, और देवताओं द्वारा प्रेषित बुद्धि से युक्त होकर अग्नि अर्थात ईशित और धियावसु ये दोनों विशेषण के द्वारा अग्नि को यहाँ अलंकृत किया गया है। तृतीय मंत्रम पठामः। हरि ओम केतुं यज्ञानां वेदस्य साधनं विप्रासो अग्निं महन्तचित्तिभिः अपांसि यस्मिन् नदिः सन्दधुर्गिरस्तस्मिन् सुनां यजमान आचक्रे केतुं यज्ञानां वेदस्य साधनं विप्रासो अग्निं महन्तचित्तिभिः अपांसि यस्मिन् नदि सन्दधुर्गिरस्तस्मिन् सुम्नानि यजमान आचके। अस्य पदपाठं पठामः। केतुं यज्ञानां विदधस्य साधनं विप्रासः अग्निं महयन्त चित्तिभिः अपांसि यस्मिन् अधि समुद्यदुः गिरः तस्मिन् सुम्नानि यजमानः आचक्रे। यज्ञानाम् अस्य भाष्यं पठामः। यज्ञानां केतुं प्रज्ञापकं विदधस्य यज्ञस्य गृहस्य वा साधनं प्राप्ति साधनम् असाधारण कारणं सन्तम् अग्नि विप्रासः। विप्रास इत्युक्ते विप्राः चित्तिभिः स्वकर्मभिः अग्नेः महन्तं पूजयन्ति, अर्थात यागे यज्ञेषु यजमानः तथा च विप्राः तस्य फल प्राप्ति हेतुः अग्निं पूजयन्ति। किंच गिरः इत्युक्ते स्तोतारः अस्मिन् अग्नौ अपांसि। अपांसि इत्युक्ते स्वनुष्ठेयानि कर्माणि अधिः सन्दधुः सन्दधते यजमानः तस्मिन् अग्नौ सुम्नानि सुखानि आचके अर्थात कामयते। ये स्तोतारः सन्ति ते अग्निं पूजयन्ति तथा च स्ववाण्यां ये स्तोतारः सन्ति ते यागेषु अग्निमाध्यमेन सुम्नानि अर्थात सुखस्य कामनां करोति। अस्य हिंदी भाष्यं पठामश्चेत् विप्रगण यज्ञ के प्रज्ञापक और यज्ञ अथवा ग्रह के असाधारण कारण अग्नि की अपने कर्मों से पूजा करते हैं, और स्तोता अर्थात जो अग्नि की का ध्यान करने वाले होता है वे क्या है, तो अग्नि में अनुष्ठान करने योग्य कर्मों को अर्पित करते हैं, और उन कर्म तेन माध्यमेन सुखानि कामयते उसके माध्यम से सुख की कामना करते हैं। चतुर्थ मंत्रम पठामः। हरि ओम पिता यज्ञानां सुरो विपश्चितां विमान अग्निर्वयुनं च वाघताम्
आविवेश रोदसी भूर्पपसा पुरप्रियो भन्दते धामभिः कविः पिता यज्ञानाम् असुरो विपश्चितां विमान् अग्निं वयुनं च वाघताम् आविवेश रोदसी भूर्पपसा पुरप्रियो भन्दते धामभिः कविः। अस्य पदपाठं पठामः। पिता यज्ञानाम् असुरः दीपः चितानां विमानम् अग्निः वयुनं च वाघताम् आविवेश रोदसी इति भूर्पपसा पुरुप्रियः भन्दते धामभिः कविः। अस्यं पठामः। यज्ञानां पिता, पिता इत्युक्ते यज्ञानां पारयिता विपश्यताम् इति अग्निः, विदुषाम् अर्थात् स्तोत्राणां मध्ये। असुरः इति कः तो बलप्रदः वाघातां मृत्युजां वयुनं यज्ञसाधनं विमानम्, अर्थात् हे अग्निः त्वं यज्ञकर्तॄणां बलं ददातु। तेन कारणेन असुरैः सह युद्धं ये असुरैः सह युद्धं करोति तेन कारणेन फलं ददातु। कथं तु विमीयते, विमीयते इत्युक्ते यज्ञस्य फलमिति विमानं, यज्ञादिकर्म साधनं, यज्ञादिकर्मस्य फलप्राप्तिहेतुः बलं ददातु। सः अग्निः भूर्पपसा अर्थात पार्थिव वैद्युतादि बहुविध रूपेण रोदसी, रोदसी इत्यस्य को अर्थः द्यावा पृथिव्योर्मध्ये प्रविशति। कः अग्निः द्यावा पृथिव्योर्मध्ये प्रविशति इति। पुरुप्रियः इत्यस्य को अर्थः मनुष्य अधिकं प्रिय, मनुष्येषु अधिकं प्रियः पुरुप्रियः, पुरु इति मनुष्यः। अतः अस्य व्युत्पत्तिः किं पुरूणां श्रेष्ठं प्रियः इति पुरुप्रियः। पुरु इत्युक्ते मनुष्याणां तथा च श्रेष्ठानां प्रियः स पुरुप्रियः। धामभिः, धामभिः इत्युक्ते तेजेन युक्तः। अग्निः किम् अग्निः तेजेन युक्तः, अग्निः तेजवत् अस्ति। तथा च कविः अग्निः भन्दते अर्थात् अनेन रूपेण यजमानः अग्निं स्तूयते इति। अस्य हिंदी भाष्यं पठामश्चेत् यज्ञों के पालक, स्तोताओं के बलदाता और ऋत्विजों को ज्ञान आदि कर्मों के साधनभूत वह अग्नि क्या है तो अपने पार्थिव एवं विद्युत आदि रूप से द्यावा पृथ्वी में प्रवेश करते हैं। और मनुष्यों में अधिक प्रिय अथवा श्रेष्ठ व्यक्तियों के प्रिय वह अग्नि क्या है तेज युक्त, तेज भीर्युक्त तथा च कवि यजमानेन स्तूयते। और यजमान जो है उस कवि इत्यस्य का अर्थः कवि क्रांतदर्शिनः, अतः यजमानः तेन स्तूयते, केन यजमानः अग्निं स्तूयते इति। अग्रिम मंत्रं पठामः। मंत्रमस्ति हरिः ओम चंद्रमग्निं चंद्ररथं हरिव्रतं वैश्वानरमप्सु सदं सर्विदं विगाहं तूर्णिं तविषीभिरावृतं भूर्निदेवा स यथुस्त्रियं ददुः। चंद्रमग्निं चंद्ररथं हरिव्रतं वैश्वानरमप्सु सदं सर्विदं विगाहं तूर्णिं तविषीभिरावृतं भूर्निदेवा स यथुस्त्रियं ददुः। अस्य पदपाठं पठामः। चंद्रम अग्निं चंद्ररथं हरिव्रतं वैश्वानरं अप्सु सदं स्वहविदं विगाहं तूर्णिं तविषीभिः आवृतं भूर्णिं देवासः इह सुश्रियं ददुः। भाष्यं पठामः। देवासः अर्थात् देवाः चंद्रम आह्लादकरम इति चंद्ररथम, अर्थात कि
चंद्रः आह्लादको रथः यस्य इति ता चंद्ररथम तम हरिव्रतम। हरिव्रतम इत्यस्य को अर्थः पिंगलवर्ण हयित्वं च यस्य वर्णः अस्ति सः हरिव्रतः। हयित्वा चमिति शाखानन्तरम् अन्ये शाखासु हयित्वं च तथा च हरिव्रतम् इति पाठान्तरम् अस्ति। अप्सुषदम् इत्यस्य को अर्थः अप्सु सीदन्तं स्वरविदं सर्वज्ञं विगाहमानं सर्वत्रं व्याप्तं तूर्णिं क्षिप्रगामिनं शत्रूणां हिंसितारं ताः तविषीभिः बलैः आवृतं भूर्णि सुश्रियं शोभनदीप्तं वैश्वानरः इह लोके आददुः। अर्थात यह अग्नि अस्ति तत्स्वरूपं किं चंद्रवत यस्य रथः अस्ति। अर्थात चंद्रः आह्लादको रथः यस्येति सः अग्निः तंकथं हरिव्रत अर्थात पिंगलवर्ण हयित्वर्णेन युक्तः तथा च अप्सु सीदन्तं सविदं सर्वज्ञं तथा च शत्रूणां शमनकर्तारः तथा च मनुष्याणाम् अन्न धन इत्यादिकं प्रदातारः तथा च बलैः आवृतं बलेन युक्तः तथा च भूर्णिं मनुष्याणां पालनकर्तारः सा अग्निः सुश्रियं। सुश्रियम् इत्युक्ते शोभनदीप्तारं वैश्वानरः अस्मिन् लोके अस्ति। अस्य हिंदी भाषा में पढ़ामश्चेत देवताओं ने आह्लादकारी और आह्लादजनक कृत वाले पिंगल वर्ण वाले और जल में विराजमान एवं सर्वज्ञ सर्वत्र व्याप्त शीघ्रगामी अथवा शत्रुओं के वध करने वाले बलशाली एवं शोभन प्रकार से दीप्तित होने वाले वैश्वानर नामक अग्नि को इस लोक में स्थापित किया। अर्थात सुश्रियम शोभन दीप्तम वैश्वानरः अस्मिन् लोके विदधाति इति। एकवारं पूर्णमन्त्रं पठामः। मन्त्रमस्ति कृतं मन्त्रं हरिः ओम् वैश्वानराय पृथुपाजसे दीपो रत्नाभिधन्तधरुणेषु गातवे अग्निर्हि देवामृतो दुवस्यथ्यथा धर्माणि सुनता न दुदूषता अंतर्दूतो रुदसीदस्म ईयते होता निषत्तो मनुषः पुरोहितः क्षयं बृहन्तं परिभूषति द्युभिर्देवेभिराग्निशितो धिया वशुः केतुं यज्ञानां व्यथस्य साधनं विप्रासो अग्निं महत्यन्तचित्तिभिः अपांसि यस्मिन्नधिराधि तो अग्निं महञ्चित्तिभिः अपांसि यस्मिन्निधि सुदं तस्मिन् सुम्नान् यजमान आचक्रे पिता यज्ञानाम् अशुरो विपश्चितां विमान अग्निर्पयुनं च वाधताम् आविवेश रोदसीं भूर्पपसा पुरप्रिया वन्दते धामभिः कविः चंद्रमग्निं चंद्ररथं हरिव्रतं ते वैश्वानरप्रसदं स्वर्चितं विगाहं तूर्णीं तविषुर्भिरावृतं भूर्णीं देवास्त्रियसुश्रियं ददुः।